इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः सुनील जोशी। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा श्रीनरेन्द्रमोदिना आवंटितः 18,000,000,000-रूप्यात्मकः राशिः नवाधिककोटिकृषकपरिवारेभ्यः प्रधानमन्त्री कृषक सम्मान निधि योजनान्तर्गतम्। उक्तं च यत् विपक्षिदलानि कृषकान् मिथ्या प्रचारेण असम्यक्रीत्या च भ्रान्तिं जनयन्ति। राष्ट्रपतिना प्रधानमन्त्रिणा च भूतपूर्वप्रधानमन्त्रिणः अटलबिहारी वाजपेयीवर्यस्य आविर्भावदिवसावसरे तस्मै श्रद्धाकुसुमानि अर्पितानि। अशेषेण राष्ट्रेण सह कोविड संक्रमणस्य स्वास्थ्यपरिष्कारपरिमितिः 0.77 इति लक्षिता। ख्रीष्टीयः पर्व क्रिसमस अशेषे जगति परिपाल्यते महदुत्साहेन। राष्ट्रपतिना प्रधानमन्त्रिणा अन्यैः गणमान्यैः च शुभकामाः प्रदत्ताः ख्रीष्टमतावलम्बिनः कृते सम्पूर्णे भारते। अपि च क्रिकेट क्रीडायां श्वो भारत ऑस्ट्रेलिया दलयोः संघट्टः। कोरोनामहामार्याः विरुद्धं देशः ऐक्यभावनया युध्यते। भवन्तोऽपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य सङ्कल्पं स्वीकुर्वन्तु। मुखावरकं सन्धारयन्तु, सामाजिकदौर्यं परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। अथ वार्ताः विस्तरेण। सूचनाप्रसारणमन्त्री प्रकाशः जावडेकरः भूतपूर्वप्रधानमन्त्रिणे अटलबिहारी वाजपेयीवर्याय तस्य जयन्त्युपलक्ष्ये श्रद्धाञ्जलिम् अर्पितवान्। तेनोक्तं यत् वाजपेयीवर्यस्य सिद्धान्ताधारितराजनीतिः तस्य जीवनं च आयत्यां यूनां कृते प्रेरणादायकं भविष्यति। श्रीजावडेकरेण एकेन दृश्यश्रव्यसन्देशमाध्यमेन अवसरे तस्य स्मरणं कृतं यदा पुणेनगर्याम् आयोजिते राजनीतिककार्यक्रमे श्री अटलबिहारी वाजपेयीवर्येण सह तस्य विशिष्टमेलनं कृतम् आसीत्। तेनोक्तं यत् अटलबिहारी वाजपेयीवर्येण स्वकीयेन अप्रतिमव्यक्तित्वेन सर्वेषां हृदयं विजितम् आसीत्। श्रीजावडेकरेण जनेभ्यः सुशासनदिवसावसरे शुभकामनाः अपि वितरिताः। राष्ट्रपतिना श्रीरामनाथकोविन्देन प्रधानमन्त्रिणा श्रीनरेन्द्रमोदिना भूतपूर्वप्रधानमन्त्रिणे अटलबिहारी वाजपेयीवर्याय जयन्तीम् उपलक्ष्य नवदिल्ल्यां सदैव अटलस्मारके इत्यत्र तस्मै श्रद्धाकुसुमानि अर्पितानि। केन्द्रीयमन्त्रिणा अमितशाहेन, राजनाथसिंहेन, निर्मलासीतारामनेन, पीयूषगोयलेन, हरदीपसिंहपुरिना, डॉ हर्षवर्धनेन, लोकसभाध्यक्षेण ओमबिरला इत्यमुना समेताः अनेकैः गणमान्यैः च भूतपूर्वप्रधानमन्त्रिणे अटलबिहारी वाजपेयीवर्याय श्रद्धाञ्जलयः अर्पिताः। प्रधानमन्त्रिणा श्रीनरेन्द्रमोदिना अद्य संसदः केन्द्रीयकक्षे भूतपूर्वप्रधानमन्त्रिणे भारतरत्न प्रतिष्ठिताय अटलबिहारी वाजपेयीवर्याय तस्मै श्रद्धाकुसुमानि अर्पितानि। तेन महते स्वतन्त्रतासंग्रामसेनानिने, शिक्षाविदे, भारतरत्नबहुलंकृताय पण्डितमदनमोहनमालवीयाय तस्य जयन्त्युपलक्ष्ये अपि श्रद्धाञ्जलयः समर्पिताः। श्रीवाजपेयीवर्यस्य 96तमे जयन्ती अवसरे श्रीनरेन्द्रमोदिना अटलबिहारी वाजपेयी इन पार्लियमेंट अ कोमोरेटिव वॉल्यूम इति पुस्तकस्य अपि विमोचनं कृतम्, यस्मिन् भूतपूर्वप्रधानमन्त्रिणः सकलजीवनस्य सम्पूर्णकार्याणां वर्णनं कृतं वर्तते। पुस्तकस्य अस्य संकलनं प्रकाशनं लोकसभासचिवालयेन कृतं वर्तते। अस्मिन् पुस्तके वाजपेयीवर्यस्य संसदि प्रदत्तानि महत्वपूर्णानि भाषणानि संकलितानि सन्ति। अस्मिन् पुस्तके भूतपूर्वप्रधानमन्त्रिणः सार्वजनिकं जीवनम् अवलम्ब्य कानिचन दुर्लभानि चित्राणि अपि वर्तन्ते। लोकसभा अध्यक्षः ओम बिरला, राज्यसभायां विपक्षीयः नेता गुलामनबी आजादः, अनेके सांसदाः अपि अवसरे अस्मिन् उपस्थिताः आसन्।
देशस्य विभिन्न भागेषु आयोज्यमानेषु कृषकसम्मेलनेषु केन्द्रीयमन्त्रिणः भागं भजन्ति। गृहमन्त्रिणा अमितशाहेन दिल्ल्यां महरौलीनगरे जनसभां सम्बोधयता उक्तं यत् प्रधानमन्त्रिणा श्रीनरेन्द्रमोदिना सार्धद्विवर्षे 10 कोटिकृषकाणां वित्तीयकोषेषु 95,000,कोटिरूप्यकाणि साक्षात् आवंटितानि सन्ति। तेनोक्तं यत् त्रयोदशोत्तर-द्विसहस्रतमवर्षत चतुर्दशोत्तर-द्विसहस्रतमवर्षं यावत् यदा यूपीए इत्यस्य प्रशासनम् आसीत् तदा आयव्ययपत्रके कृषकाणां कृते 61,900 कोटिरूप्यकाणि आवंटितानि आसन्। श्रीमोदिना तत्संवर्ध्य 1,04,399 कोटिरूप्यकात्मकं कृतं वर्तते। श्री अमितशाहेन उदीरितं यत् वास्तविकरूपेण श्रीनरेन्द्रमोदी कृषकाणां शुभचिन्तको वर्तते। रक्षामन्त्रिणा राजनाथसिंहेन अद्य दिल्ल्यां सभा सम्बोधिता। तेन आश्वासितं यत् मोदीप्रशासनं एतादृशं किमपि नैव आचरयिष्यति यत् कृषकाणां हिते न स्यात्। तेनोक्तं यत् वार्ताभिमुखीकरणेन सर्वासां समस्यानां समाधानं सम्भवं वर्तते। तेन अग्रे उक्तं यत् श्रीनरेन्द्रमोदी कृषकै सह संवादसंस्थापनं वाञ्छति अतः तेन कृषका वार्तालापाय आमन्त्रिता सन्ति। राजधान्यां दिल्ल्यां स्वास्थ्यमन्त्री डॉ हर्षवर्धनेन अपि कमलानगरे वित्तमन्त्रिणा निर्मला सीतारामन्वर्यया रंजीतनगरे कृषका सम्बोधिता। आवासनागरमन्त्रिणा श्रीहरदीपसिंहपुरिना अपि जनकपुर्यां कृषकसम्मेलनं सम्बोधितम्। भवन्तः भवत्यश्च संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः शृण्वन्ति। प्रधानमन्त्रिणा श्रीनरेन्द्रमोदिना अद्य प्रधानमन्त्री कृषक सम्माननिधि इति योजनान्तर्गतं वित्तीयलाभस्य अपरः भागः दृश्यश्रव्यान्तर्जालमाध्यमेन लाभार्थिभ्यः कृषकपरिवारेभ्यः आवंटितः। तेन 18 कोटितोऽधिकराशिः प्रायः 9 कोटिकृषकेभ्यः तेषु वित्तीयकोषेषु सम्प्रेषितः। अवसरेऽस्मिन् प्रधानमन्त्रिणा 6 राज्यैः लाभार्थिभ्यः कृषकेभ्यः सह वार्ता आचरिता। कृषकैः पीएम किसान इति योजनाविषये अन्येषु विभिन्न प्रशासकीय कल्याणकार्यक्रमविषयेषु च स्वकीयाः अनुभवाः अपि प्रधानमन्त्रिणा सह प्रस्तुताः। कृषकैः उक्तं यत् ते सर्वे प्रधानमन्त्री कृषक सम्मान निधि इति योजनातः लाभान्विताः सन्ति। अनया योजनया कारणेन एव तेषाम् उत्पादनं विवर्धयितुं साहाय्यं जातम्। एकः कृषकस्य वचः आसीत् यत् प्रधानमन्त्री कृषक योजनया शस्यविविधता आनयन कार्यक्रमेण च असौ स्वकीयम् उत्पादनं कृषि उपज विपणन समितेः महापणात् बहिः विक्रेतुम् अर्होऽस्ति। किञ्च स्वकीयस्य परिवारस्य कृते अधिकः लाभः प्रदातुं शक्यते। प्रधानमन्त्रिणा उक्तं यत् असौ दुःखमनसो वर्तते यत् पश्चिमबंगालस्य 70 लक्षाधिकाः कृषकाः प्रधानमन्त्री कृषक योजनातः लाभान्विताः न सन्ति। तेनोक्तं यत् पश्चिमबंगालस्य 23 लक्षकृषकैः अस्याः योजनायाः लाभप्रापणार्थम् ऑनलाइन इति अन्तर्जालीयम् आवेदनं कृतम् आसीत् परञ्च तत्रत्येन राज्यप्रशासनेन सत्यापनप्रक्रिया निषिद्धा कृता। तेन अग्रे उक्तं यत् कृषकाणां शस्यकृते उत्कृष्ट आगोपसुविधाः उपलब्धयितुं प्रधानमन्त्री शस्यागोपयोजना आरब्धा वर्तते यया कोटिमिताः कृषकाः लाभं स्वीकुर्वन्ति। कोविड महामारीतः निरसनाय भारतेन रचितं कीर्तिमानम्। महामारी प्रकरणेषु अनारतं अपचित्या सह संक्रमितरोगिसंख्यायां न्यूनता परिगण्यते यतो हि 0.78 वर्तते। अधिदेशं कोरोना संक्रमणस्य अस्य सक्रियरोगिणां संख्यायां विगते अहोरात्रे प्रायः 2,000 जनानाम् अपचितिः दृश्यते। संक्रमितरोगिणाम् आहत्य संख्या 81,200,000मिता वर्तते। कोविड संक्रमणतः स्वस्थीभवनस्य परिमित्याम् अपि परिष्कारः दृश्यते। एतत् विवर्ध्य 0.77 वर्तते। अधुना यावत् आहत्य 97,17,000 संक्रमिताः रोगिणः स्वस्थाः जाताः सन्ति। भारतीय क्रिकेटवृन्दं श्वः ऑस्ट्रेलियादेशस्य मेलबर्न इत्यत्र द्वितीयं टेस्ट मैच इति क्रीडिष्यति। बीसीसीआई इत्यनेन भारतीयदलस्य 11
क्रीडकानाम् उल्लेख कृतो वर्तते। विराटकोहली इत्यस्य अनुपस्थित्यां अजिंक्य रहाणे